कालिका हृदयं कालीरहस्ये महाकौतूहल दक्षिणा काली हृदयस्तोत्रम्। श्री गणेशाय नमः। श्री उमा महेश्वराभ्यां नमः। अथ श्री कालिका हृदय प्रारंभः। श्री महाकाल उवाच महाकौतूहलस्तोत्रं हृदयाख्यं महोत्तमं शृणु प्रिये महागोप्यं दक्षिणायाः सुगोपितम्। अवाच्यमपि वक्ष्यामि तव प्रीत्या प्रकाशितम् अन्येभ्यः कुरु गोप्यं च सत्यं सत्यं च शैलजे। श्रीदेवी उवाच कस्मिन् युगे समुत्पन्नं केन स्तोत्रं कृतं पुरा तत्सर्वं कथ्यतां शम्भो दयानिधे महेश्वर। श्रीमहाकाल उवाच पुरा प्रजापतेः शीर्षच्छेदनं कृतवानहं ब्रह्म हत्याकृतैः पापैर्भरवत्वं ममागतं। ब्रह्महत्या विनाशाय कृतं स्तोत्रं मया प्रिये कृत्या विनाशकं स्तोत्रं ब्रह्महत्या पहारकम्। ओम अस्य श्री दक्षिणकाल्या हृदयस्तोत्रमन्त्रस्य श्री महाकाली ऋषिः उष्णिक् छन्दः श्री दक्षिणकालिका देवता क्रीं बीजं ह्रीं शक्तिः नमः कीलकं सर्वत्र सर्वदा जपे विनियोगः। अथ हृदयादिन्यासः। ओं क्रां हृदयाय नमः। ओं क्रीं शिरसे स्वाहा। ओं क्रूं शिखायै वषट्। ओं क्रैं कवचाय हुं। ओं क्रौं नेत्रत्रयाय वौषट्। ओं क्रः अस्राय फट् इति हृदयादिन्यासः। अथ ध्यानम्। ओं ध्यायेत् कालीं महामायां त्रिनेत्रां बहुरूपिणीं चतुर्भुजां ललज्जिन्नां पूर्णचन्द्रनिभाननां नीलोत्पलदलप्रख्यां शत्रुसङ्गविदारिणीं नरमुण्डं तथा खड्गं कमलं वरदं तथा बिभ्राणां रक्तवदनां दंष्ट्रालीं घोररूपिणीं अट्टाटहासनिरतां सर्वदा च दिगम्बरं शवासनस्थितां देवी मुण्डमाला विभूषिताम् इति ध्यात्वा महादेवीं ततस्तु हृदयं पठेत्। ओं कालिका घोररूपाढया सर्वकामफलप्रदा सर्वदेवस्तुता देवी शत्रुनाशं करोतु मे। ह्रीं ह्रीं स्वरूपिणी श्रेष्ठा त्रिषु लोकेषु दुर्लभा तव स्नेहान् मया ख्यातं न देयं यस्य कस्यचित्। अथ ध्यानं प्रवक्ष्यामि निशामयपरात्मिके यस्य विज्ञानमात्रेण जीवन्मुक्तो भविष्यति। नागयज्ञोपवीताञ्च चन्द्राद्वर्कृतशेखरं जटाजूटाच्च सच्चिन्त्य महाकालसमीपगम्। एवं न्यासादयः सर्वे ये प्रकुर्वन्ति मानवाः प्राप्नुवन्ति च ते मोक्षं सत्यं सत्यं वरान्ने। यन्त्रं शृणुं परं देव्याः सर्वार्थसिद्धिदायकं गोप्यं गोप्यतरं गोप्यं गोप्यं गोप्यतरं महत् त्रिकोणं पंचकं साष्टकमलं भूपुरान्वितं मुण्डपङ्किं च ज्वालां च काले यन्त्रं सुसिद्धिदं मन्त्रं तु पूर्वकथितं धारयस्व सदा प्रिये। देव्या दक्षिणकाल्यास्तु नाममालां निशामय काली दक्षिणकाली च कृष्णरूपा परात्मिका मुण्डमाला विशालाक्षी सृष्टिसंहारकारिका स्थितिरूपा महामाया योगनिद्रा भगात्मिका भगसर्पे पानरता भगोद्योता भगाङ्गजा आद्या सदा नवाघोरा महातेजः करालिका प्रेतवाहा सिद्धिलक्ष्मी रनिरुद्धा सरस्वती एतानि नाम माल्यानि ये पठन्ति दिने दिने तेषां दासस्य दासोऽहं सत्यं सत्यं महेश्वरी। ओं कालीं कालहरां देवीं कंकालबीजरूपिणीं कालरूपां कलातीतां कालिकां दक्षिणां भजे कुण्डगोलप्रियां देवीं स्वयंभूकुसुमे रताम् इति प्रियां महारौद्रीं कालिकां प्रणमाम्यहम्। दूती प्रिया महादूतीं दूती योगेश्वरीं परां दूतो योगोद्भवरतां दूती रूपां नमाम्यहम्। क्रीं मन्त्रेण जलं जप्त्वा सप्तदा सेचनेन तु सर्वे रोगा विनश्यन्ति नात्र कार्या विचारणा। क्रीं स्वाहान्तैर्महामन्त्रैश्चन्दनं साध्ययेत् ततः तिलकं क्रियते प्राज्ञैर्लोको वश्यो भवेत् सदा। क्रीं हूं ह्रीं मन्त्रजप्तेश्च ह्यच्छतैः सप्तभिः प्रिये महाभयविनाशश्च जायते नात्र संशयः। क्रीं ह्रीं हूं स्वाहा मन्त्रेण श्मशानाग्निं च मन्त्रयेत् शत्रुर्गृहे प्रतिक्षिप्त्वा शत्रुर्मृत्युर्भविष्यति। हूं ह्रीं क्रीं चैव उच्चाटे पुष्पं संशोध्य सप्तदा रिपूणां चैव चोच्चाटं नयत्येव न संशयः। आकर्षणे च क्रीं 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 जप्त्वा क्षतान् प्रतिक्षिपेत् सहस्रयोजनस्ता च
शीघ्रमागच्छति प्रिये। क्रीं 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 हूं हूं ह्रीं ह्रीं च कञ्चलं शोधितं तथा तिलकेन जगन्मोह सप्तधा मन्त्रमाचरेत्। हृदयं परमेशानि सर्वपापहरं परम् अश्वमेधादियज्ञानां कोटिकोटिगुणोत्तरं कन्यादानादिदानानां कोटिकोटिगुणं फलम् दूतीयागादियागानां कोटिकोटिफलं स्मृतं गङ्गादिसर्वतीर्थानां फलं कोटिगुणं स्मृतम् एकदा पाठमात्रेण सत्यं सत्यं मयोदितं कौमारी स्वेष्टरूपेण पूजां कृत्वा विधानतः पठेत् स्तोत्रं महेशानि जीवन्मुक्तः च उच्यते। रजस्वलाभकं दृष्ट्वा पठेदेकाग्रमानसः लभते परमं स्थानं देवी लोके वरानने। महादुःखे महारोगे महासङ्कटके दिने महाभये महाघोरे पठेतस्तोत्रं महोत्तमं सत्यं सत्यं पुनः सत्यं गोपायेन् मातृजारवत् इति कालीरहस्ये श्रीकालीहृदयं समाप्तम्।